नमो वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः त्वामेकदा गुरुमरुल्पुरनाथवोढुं गाढाधिरूढगरिमाणमपारयन्ति मातानिधाय शयने किमिदं दैरीध्यायन्द्यचेष्टद गृहेषु निविष्टशङ्गा तावद्विदूरमुपकर्णितघोरघोष व्याजम् विपंसु पडलि परिपूरिदाशा वात्या बभव स किल दैत्यवरस्तृणावर्ताख्यो जहारजनमानसहारिणम् त्वाम् उद्दामपंसुतिमिरासदृष्टिपादे द्रष्टुम् किमप्यकुशले पशुपाललोके हा बालकस्य किमिति त्वदुपन्तमास मादा भवन्तमविलोक्य पृशम् जुरोद तावः सदानवरो विज दीनमूर्तिम् भावल्कभारपरिधारणलूनवेगा सङ्गोजमाप तदनुक्षदपंसुघोषे घोषे व्यदायद भवल् जननी निनादा रोधोपकर्णनवशात् उपगम्य गेहम् क्रन्दल् सुनन्दमुखगोपकुलेषु दीना खिल मुक्तिकरं मुमुक्षुत्वय्यप्रमुञ्जदि पपादवियल् प्रदेशाकुलास्तदनुगो बगणाबहिष्ट पाषाणपृष्टभुविदेहमधिस्तविष्टम् प्रैक्षन्दहन्द निवदन्तममुक्ष्य वक्ष्यक्षीणमे भज भवन्दमलं हसन्दम् ग्रावप्रपादपरिपिष्टगरिष्ठदेहभ्रष्टासु दुष्टजनिजोपरि दृष्टहासम् आज्ञानमम्बुजगरेण भवन्दमेत्य गोपादधुर्गिरिवरादिवनीलरत्नम् एकैकमाशु परिगृह्य निगामनन्दनन्दादिगोपरिरक्तविजुम्बिदाङ्गम् आदाुकाम परिशङ्गित गोपनारी हस्ताम्बुजप्रभदिदम् प्रेणुमो भवन्तम्